भक्तामरप्रणतमौलिमणिप्रभाणां मुद्योतकं दलितपापतमोवितानं सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानां। यः संस्तुतः सकलवाङ्मयतत्त्वबोधात् दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्रोतैर्जगत्त्रितयचित्तहरैरुदारैः स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रं। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतद्रपोऽहं बालं विहाय जलसंस्थितमिन्दुबिम्बं मन्यः कैक्षति जनः सहसा ग्रहीतुम्। वक्तुं गुणाङ्गुणसमुद्रशशाङ्ककान्तान् कस्ते शमः सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रं को वा तरितुमलमम्बुनिधिं भुजाभ्यां। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः। प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रं नाभ्येति किं निजशिशोः परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मां। यत्कोकिलः किल मधौ मधुरं विरोति तच्चामृचारुकलिका निकरैकहेतुः। त्वत्संस्तवेन भवसन्ततिसन्निबद्धं पापं क्षणाक्षयमुपैति शरीरभाजाम्। आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नविविशार्वर्मन्धकारम्। मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति सतां नलिनीदलेषु मुक्ताफलद्युतिमुपैति ननूदबिन्दुः। आस्तां तवस्तवनमस्तसमस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभिष्टुवन्तः। तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं यैः नात्मसमं करोति। दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षुः। पीत्वा पयः शशिकरद्युतिदुग्धसिन्धो क्षारं जलं जलनिधेरिसितुं क इक्षेत्। यैशान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत। तावन्त एव खलु तेऽप्यणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्व ते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानं। बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति। ये संसृतास्त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीर्तं मनागपि मनो न विकारमार्गं। कल्पान्तकालमरुता चलिताचलेनं किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिर्पवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्भोधरोदरनिरुद्ध महाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानं। विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगत्पूर्वशशाङ्कबिम्बम्। किं शर्वरीषु शशिनान्हि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमः सुनाथ। निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रैः। ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु। तेजो महामणिषु याति यथा महत्त्वं नैवं तु काचिशकले किरणाकुलैऽपि। मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्या सुतं तदुपमं जननी प्रसूता। सर्वा दिशो दधति भानि सहस्ररश्मिं प्राच्येव दिग्जनयति स्फुरदंशुजालम्। त्वामामनन्ति मुनयः परमं पुमांसमादित्यवर्णममलं तमसः पुरस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था। त्वामाव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं। योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात्। धातासि धीरशिवमार्गविधेर्विधानाद् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय। तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैर्विशेषैस्त्वं संसृतो निर्वकाशितया मुनीशैः। दोषैरुपातिविविधाश्रयजातगर्वैः स्वप्नान्तरेऽपि न कदाचिदपीक्षितोषि। उच्चैर्शोकतरुसंश्रितमुन्मयूख मा भाति रूपममलं भवतो नितान्तं। स्पष्टोल्लसत्किरणमस्ततमो वितानं बिम्बं रवेरिव पयोधर पार्श्ववर्ती। सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुः कनकावदातं। बिम्बं वियद्विलसदंशुलतावितानं तुङ्गोदयादृशिर्शिव सहस्ररश्मे। कुन्दावदात् चलचामरचारुशोभं विभ्राजते तव वपुः कलधौतकान्तं। उद्यक्षशाङ्कशुचिनिर्झरवारिधार मुच्चैस्तटं सुरगिरेरिव शातकुम्भम्। छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्ततं स्थगितभानुकरप्रतापं। मुक्ताफलप्रकरजालविवृद्धशोभं प्रख्यापय त्रिजगतः परमेश्वरत्वं। गम्भीरताररवपूरितदिग्विभागास्त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः। सद्धर्मराज जय घोषण घोषकः सन् खेदुन्दुर्भिध्वनति ते यशसः प्रवादी। मन्दार सुन्दर न मेरु सुपारिजात सन्तानकादि कुसुमोत्कर वृष्टिरुद्धा। गन्धोदबिन्दु शुभ मन्द मरुत्प्रपाता दिव्या दिवः पतति ते वचसां ततिर्वा। शुम्भत्प्रभावलय भूरि विभा विभोस्ते लोकत्रये दुतिमतां दुतिमाक्षिपन्ति। प्रोद्यद्दिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि निशामपि सोम सोम्याम्। स्वर्गापवर्गगम मार्ग विमार्गणेष्ठः सद्धर्मतत्त्वकथनैकपटुस्त्रिलोक्यः। दिव्याध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणैः प्रयोज्यः। उन्निद्र हेम नव पङ्कज पुञ्ज कान्ति पर्युल्लसन्नख मयूख शिखाभिरामौ। पादौ पदानि तव यत्र जिनेन्द्र धत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति। इत्थं यथा तव विभूतिर्भुजिनेन्द्र धर्मोपदेशन विधौ न तथा परस्य। यादृक्प्रभादिन्कृतः प्रहतान्धकारा तादृक् कुतो ग्रहगणस्य विकासिनोऽपि। श्चोतन्मदाविलविलोलकपोलमूल मत्तभ्रमद्भ्रमरनादविवृद्धकोपम्। ऐरावताभमिभमुद्धतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानाम्। भिन्नैव कुम्भगलदुज्ज्वलशोणिताक्ता मुक्ताफलप्रकरभूषितभूमिभागः। बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंसृतं ते। कल्पान्तकालपवनोद्धतवह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गं। विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्यशेषं। रक्तेषणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन्तम्। आक्रामति क्रमयुगेण निरस्तसङ्कस्त्वन्नाम नागदमनी हृदयस्य पुंसः। वल्गत्तुरङ्गगजगर्जित भीमनाद माजौ बलं बलवतामपि भूपतीनाम्। उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तिनात्तम इवाशुभिदामुपैति। कुन्ताग्रभिन्न गजशोणितवारिवाहा वेगावतारतरणातुर्योध भीमे। युद्धे जयं विजित दुर्जय जेय पक्षास्त्वत्पादपङ्कजवनाश्रयिणो लभन्ते। अम्भो निधो क्षुभित भीषण नक्रचक्र पाठीन पीठ भय दोल्वण वाडवाग्नौ। रङ्गतरङ्ग शिखर स्थित यान पात्रास्त्रासं विहाय भवतः स्मरणाद् व्रजन्ति। उद्भूत भीषण जलोदर भार भुग्नाः शोच्यां दशामुपगताश्युत जीविताशाः। त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपाः। आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिघृष्टजङ्घाः। त्वन्नाम मन्त्रमनिशं मनुजा स्मरन्तः सद्यः स्वयं विगतबन्धभया भवन्ति। मत्वद्विपेन्द्र मृगराज दवानलाहि सङ्ग्रामवारिधि महोदर बन्धनोत्थं। तस्याशु नाशमुपयाति भयं भियेव यस्तावकं स्थमिमं मतिमानधीते। स्त्रोस्त्रजं तव जिनेन्द्र गुणैर्निबद्धां। भक्त्या मया विविधवर्णविचित्रपुष्पां दत्ते जनो यैः कण्ठगतामजस्रं तं मानतुङ्गमवशासमुपैति लक्ष्मीः।